नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य सप्ताधिकद्विशततमः पाठः प्रारभ्यते। विगते पाठे षञ्ज स्वङ्गे संगे षञ्ज संगे इति धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे दृशिर्प्रेक्षणे इति धातुम् आरभ्य यथाशक्यं धातूनां रूपाणि उच्यन्ते। प्रेक्षणे अर्थात् दर्शने, दर्शने अर्थे दृश धातुः वर्तते। अयं धातुः इरित् वर्तते। इर इति संज्ञा वाच्या इति वार्तिकेन इरः इति संज्ञा भवति। इरित्वस्य फलम् इरितो वा इति सूत्रेण लुङिलकारे विकल्पेन चलेः स्थाने सेजादेशं बाधित्वा अङ्गादेशो भवति। तेन लुङि रूपद्वयं भविष्यति। अङ्गादेश पक्षे अङ्गादेशाभाव पक्षे च। दृश धातोः स्थाने सार्वधातुकेषु लकारेषु शिति शपि प्रत्यये परतः पश्यादेशो भवति। पाघ्राद् मा स्थां ना दान् दृश्यर्ति सर्ति शद सदां पीब जिघ्र धम तिष्ठ मन यच्छ पश्यर्छ धौ शीयसीधा इति सूत्रेण। तेन सार्वधातुकेषु चतुर्षु लकारेषु पश्य इति धातोः रूपाणि भवन्ति। शपि अकारे अतोगुणे पररूपे पश्य इति आदेशः अकारान्तः अस्ति, अतः अतोगुणे इति पररूपेण पश्य इति रूपं भवति। तत्र प्रत्यययोगे लडादिषु चतुर्षु लकारेषु रूपाणि प्रथमं वक्तव्यानि। लटि पश्यति पश्यतः पश्यन्ति, पश्यसि पश्यथः पश्यथ, पश्यामि पश्यावः पश्यामः। लोटि पश्यतु पश्यतात् पश्यतां पश्यन्तु, पश्य पश्यतात् पश्यतं पश्यत, पश्यानि पश्याव पश्यामः। लङि अपश्यत् अपश्यताम् अपश्यन्, अपश्यः अपश्यतम् अपश्यत, अपश्यम् अपश्याव अपश्यामः। विधिलिङि पश्येत् पश्येतां पश्येयुः, पश्येः पश्येतं पश्येत, पश्येयं पश्येव पश्येम। मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पंडितः। पश्य तत्र लोटि लकारे प्रयोगः मध्यम पुरुषैकवचने। सार्वधातुकेषु लकारेषु रूपाणि उक्तानि। आर्धधातुकेषु लकारेषु दृश धातोः एव रूपाणि भवन्ति। अयं दृश धातुः अनिट् वर्तते। अनिट् कारिकासु पठितो वर्तते। कृषिर् दंशि दिशि दृश मृष ऋष रुष लिश विष स्पृशः कृषिः। तेन लुडादिषु लकारेषु इडागम निषेधो भविष्यति, किन्तु लिटि लकारे क्रादिनियमेन इडागमो भवति। तत्र यथा वमयोः क्रादिनियमेन नित्यम् इट् भवति, तथैव
मध्यम पुरुषैकवचने थलि अपि क्रादिनियमेन नित्यम् इडागमः प्राप्तः। तस्य नित्यप्राप्तस्य इडागमस्य विकल्पाय सूत्रं वर्तते, तत् उद्ध्रियते विभाषा सृजिदृशोः। आभ्यां थल इड वा स्यात्। अचस्तास्वत् थल्यनितो नित्यम् इति सूत्रात् थलि इति पदम् अनुवृत्तम्। गमे रिट् परस्मैपदेषु इति सूत्रात् इट् इति पदम् अनुवृत्तम्। पदद्वयम् अत्र सूत्रे वर्तते। सृजिदृशोः इत्यत्र या षष्ठी सा पंचम्यर्थे वर्तते। तेन थलि इत्यस्य सप्तम्याः षष्ठ्यन्ततया विपरिणामो भवति। तस्मादित्युत्तरस्य तेन सूत्रस्य अर्थो भवति आभ्यां सृजि दृग्भ्यां परस्य थलः इट् वा स्यात् विकल्पेन इडागमो भवति। क्रादिनियमेन तो नित्यं प्राप्तः, यतो हि अयं दृश धातुः नास्ति अजन्तः नास्ति अकारवान्, अतः अचस्तास्वत् इति सूत्रेण उपदेशे त्वतः इति सूत्रेण वा थलः इडागम निषेधो न प्राप्तो भवति। अतएव ऋतो भारद्वाजस्य इति भारद्वाज नियमोपि न प्रवर्तते। तेन क्रादिनियमेन नित्यम् इडागमे प्राप्ते विभाषा सृजिदृशोः इति सूत्रेण इडागमः विकल्पेन भवति। इडागम पक्षे एकं रूपम्, इडागमाभाव पक्षे द्वितीयं रूपम्। तत्र इडागमाभाव पक्षे अमागम विधानाय सूत्रं वर्तते। तत्सूत्रम् अपि उद्धृतम् अस्ति सृजिदृशोर्झल्यमकिति। अत्र सूत्रे कति पदानि सन्ति? सृजिदृशोः इति एकं, झलि द्वितीयम्, अकिति इति तृतीयम्। झलि अम् इति तृतीयम्, अकिति इति चतुर्थम्। चत्वारि पदानि सन्ति। सूत्रस्य अर्थः कः? अनयोः सृजिदृशोः अमागमः स्यात्। अम् इति आगमो भवति। कुत्र भवति? झलादौ अकिति प्रत्यये परतः। यह प्रत्ययः झलादिः अस्ति, किंच कित् नास्ति, कित् भिन्नः अस्ति। तादृशे प्रत्यये परतः सृजधातोः दृशधातोश्च अमागमो भवति। अनन्तरं विकल्पेन विहितम् अस्ति। तत्सूत्रं पूर्वम् आगतम्। अनुदात्तस्य चर्दुपधस्यान्यतरस्यां तेन विकल्पेन भवति। ये धातवः अनुदात्ताः सन्ति, ऋदुपधाः सन्ति, तेभ्यः धातुभ्यः अथवा तेषां धातूनाम् अमागमादेशो विकल्पेन भवति। सृजिदृशोस्तु नित्यं भवति। अनेन सूत्रेण नित्यम् अमागमो विधीयते। दृशधातुः यः अनिट् वर्तते तस्य अमागमे कृते इडभावपक्षे झलादिः अकित् वर्तते। थकारः झल वर्तते। थ प्रत्ययः झलादिः अस्ति, किंच पित्वात् स कित् नास्ति। अपितः भवति कित् संज्ञा। असंयोगात् लिट् कित्, असंयोगात् परः अपित् लिट् कित् स्यात्। तिप् शिप् मिपः एते त्रयः पितः सन्ति। सिपः आदेशः अस्ति थल्, तस्य पित्वात् कित् संज्ञायाः अभावो वर्तते, अतः अकित् अस्ति। अतः थलि परे धातोः अमागमो भवति। प्रथम पुरुषे त्रिषु वचनेषु तु रूप साधने कोऽपि विशेषो नास्ति।
धातोः लिटि लिटः स्थाने तिवादेशे तिपहणलादेशे धातोर्द्वित्वे अभ्यासे ऋकारस्य उरत इति अत्वे रप्रत्वे हलादिशेषे द दृश अ धातोः उपधायाः ऋकारस्य पुगन्त लघुपधस्य च इति गुणे ददर्श इति एकवचने रूपम् द्विवचने बहुवचने च कित्वात् अतुष अपि कित् वर्तते उस अपि कित् वर्तते कित्वात् तयोः प्रत्यययोः परतः धातोः गुणो न भवति अपितु सम्मेलने रूपं भवति ददृशतुः ददृशुः। प्रथम पुरुषे त्रिषु वचनेषु एतानि रूपाणि कानि ददर्श ददृशतुः ददृशुः। मध्यम पुरुषैक वचने सिपः स्थाने थलादेशे थस्य इडागमे प्राप्ते आर्धातुकस्य बलादेः तस्य एका च उपदेशेनुदात्तात् इति निषेधे ततः क्रीश्री भ्रीभ्री स्तुद्रु श्रु श्रुवो लिटि इति क्रादिनियमेन नित्यम इडागमे प्राप्ते अत्र भारद्वाज नियमो न प्रवर्तते धातोः अजन्तत्वाभावात् अकारवत्वाभावाच्च अतः तम प्राप्तम नित्यम इडागमं बाधित्वा विभाषा सृजिदृशोः इति सूत्रेण विकल्पेन इडागमो भवति। इडागम पक्षे गुणो भवति अकित वर्तते प्रत्ययः इडागम पक्षे अमादेशागम प्रसंगो नास्ति अतः धातोः ऋकारस्य गुणे रपरत्वे अर इति आदेशो भवति ऋकारस्य स्थाने यथा प्रथम पुरुषैक वचने ददर्श तथा मध्यम पुरुषैक वचने ददर्शिथ इति रूपम्। इडागमा भाव पक्षे ददृश अग्रे थ इति वर्तते अत्रापि गुणः प्राप्तः अस्ति थ इति प्रत्ययः अपि तु वर्तते तस्मिन् परतः प्राप्तं गुणं बाधित्वा श्रीयदृशोर्झल्यम् अकिति इति सूत्रेण झलादौ अकिति थ प्रत्यये परतः दृश धातोः अमागमो भवति मित्वात् अम इति आगमः ऋकारात् परः भवति मिदचोन्त्यात् परः अन्त्यात् अचः परः दृश इत्यत्र एक एव अच वर्तते स एव आदिः स एव मध्यः स एव अन्त्यः त अन्त्यः यः ऋकारः तस्मात् परः अं भवति अमि कृते रूपं जातं द द्रि अ श अग्रे थ अकारे परे ऋकारस्य इको यणचि इति यणादेशेन रेफादेशो भवति रेफादेशे कृते किं रूपं जातं द द्रश थ धातोः शकारः तालव्यः वर्तते तस्य तालव्य शकारस्य झलि थकारे परे मूर्धन्यादेशो भवति केन सूत्रेण तालव्य शकारस्य स्थाने मूर्धन्यादेश विधानार्थं सूत्रं स्मरणीयम् भ्रज भ्रज श्रीज मृज यज राज भ्राजच्छ शांग शः अन्ते वर्तते तालव्य शकार शांग तो तालव्य शकारस्य स्थाने मूर्धन्यादेशो भवति किं रूपं जातं दद्रश ठ ठ ठकारस्य ष्टुत्वेन ठकारादेशो भवति तर्हि रूपं सिद्धं दद्रष्ठ इडागम पक्षे गुणे ददर्शित इडागमा भाव पक्षे अमादेशे शकारस्य षत्वे थकारस्य ष्टुत्वे दद्रष्ठ इति रूपम्। द्विवचने बहुवचने च कित्वात् गुणाभावः ददृशथुः ददृश उत्तम पुरुषैक वचने गुणे ददर्श द्विवचने बहुवचने च कित्वात् गुणाभावे अक्रादिनियमेन वमयोः इडागमे ददृशिव ददृशिम एवं प्रकारेण लिटः सर्वाणि रूपाणि साधयित्वा दर्शितानि
तानि रूपाणि सन्ति ददर्श ददृशतुः ददृशुः ददर्शिथ दद्रष्ट ददृशतुः ददृश ददर्श ददृशिव ददृशिमान्। अत्र मध्यम पुरुषैकवचनस्य रूपद्वयं लिखितं दद्रष्ट ददर्शिथ इति। अग्रे लुटि लकारे तासि हि प्रत्ययो भवति। तास् अपि झलादिः वर्तते अकित् वर्तते, अतः तस्मिन् परतः धातोः अमागमो भवति। अमागमे कृते यणि दृश् इत्यस्य द्रश् इति रूपं भवति। द्रश् अग्रे ता, अत्रापि तालव्य शकारस्य भ्रश्च भ्रस्जेति सूत्रेण मूर्धन्यादेशः। मूर्धन्य शकारस्य योगे तकारस्य ष्टुत्वेन टकारः, अतः रूपाणि भवन्ति द्रष्टा द्रष्टारौ द्रष्टारः, द्रष्टासि द्रष्टास्थः द्रष्टास्थ, द्रष्टास्मि द्रष्टास्वः द्रष्टास्मः। लृटि लकारे स्यः प्रत्ययो भवति। अयं स्य प्रत्ययः अपि झलादिः अकित् वर्तते, अतः अस्मिन् प्रत्यये परेपि दृश् इत्यस्य अमागमो भवति। अमागमे यणि द्रश् इति रूपं भवति। द्रश् इत्यत्र शकारस्य तालव्यस्य मूर्धन्यादेशः। मूर्धन्य शकारस्य षाढोः कः सि इति सकारे परतः ककारादेशो भवति। ककारात् परस्य सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशो भवति। क श वर्णयोः योगे क्ष इति रूपं जायते, तेन रूपाणि भवन्ति द्रक्ष्यति द्रक्ष्यतः द्रक्ष्यन्ति, द्रक्ष्यसि द्रक्ष्यथः द्रक्ष्यथ, द्रक्ष्यामि द्रक्ष्यावः द्रक्ष्यामः। लोटि लङि विधिलिङि लकाराणि रूपाणि येषु लकारेषु रूपाणि उक्तानि एव। अग्रे आशीर्लिङ् लकारो वर्तते। अत्र यासुट् भवति आगमः तिवादीनां प्रत्ययानां, स च तिदाशिषि इति सूत्रेण कित् भवति, किञ्च सः झलादिरपि नास्ति, अतः तत्र परतः अमागमप्रसङ्गो नास्ति। कित्वात् दृशधातोः उपधायाः हरिकारस्य गुणोपि न भवति, किङ्ति च इति निषेधात्, अतः रूपाणि भवन्ति दृश्यात् दृश्यास्तां दृश्यासु, दृश्याः दृश्यास्तं दृश्यास्त, दृश्यासं दृश्यास्व दृश्यास्म। इदानीं लुङ् लकारः आगतः। पूर्वमेव उक्तम् इरित्वात् लुङि चलेः स्थाने अङ्गादेशो भवति विकल्पेन इरितो वा इति सूत्रेण। अमागम पक्षे प्रथमं रूपाणि साधनीयानि, ग्रन्थे लिखितम् इरित्वात् अङ् वा इरितो वा इति सूत्रेण। यदा चलेः स्थाने अङ्गादेशो भवति तदा अङः ङित्वात् तस्मिन् परतः दृशधातोः उपधाभूतस्य ऋकारस्य यः गुणः प्राप्तः पुगन्तलघुपधस्य च इति सूत्रेण तस्य गुणस्य निषेधः प्राप्तो भविष्यति। ङिति च अङ् वर्तते, तस्मिन् ङिति परतः गुणनिषेधः प्राप्तः अस्ति। तं प्राप्तं गुणनिषेधं बाधित्वा गुणादेश विधानाय सूत्रं वर्तते। तत् सूत्रम् उल्लिखितम् अस्ति। ऋडिदृशोङि गुणः ऋडिवर्णान्तानां दृशेश्च गुणः स्यात् अङि। अस्मिन् सूत्रे ऋडिदृशः इति षष्ठ्येकवचनान्तं रूपम् अङि सप्तम्येकवचनान्तं गुणः प्रथमैकवचनान्तं। अत्र
ऋडिदृशः इति पदस्य अर्थो भवति ऋडिवर्णान्तानां दृशेश्च। ऋडि इत्यत्र अङ्गविशेषणतया तदन्तविधिर्भवति। अतः ऋडि इत्यनेन ऋवर्णान्ताः धातवः गृह्यन्ते। किञ्च दृशधातुः पृथक् उल्लिखितः। एतेषां धातूनां गुणो भवति कुत्र अङि अङि प्रत्ययेपि। यद्यपि अङ् प्रत्ययः ङित् अस्ति, ङित्वात् यद्यपि किङ्पि च इति निषेधः प्राप्तः, किन्तु स निषेधो न प्रवर्तते, अपि तु अङि प्रत्यये परतः ऋडिदृशोङि गुणः इति सूत्रेण गुणादेशो भवत्येव। अतः दृश धातोः लुङि अडागमे लुङः स्थाने प्रथम पुरुषैकवचने तिवादेशे चिलिलिङि लुङि इति चलौ चलेः स्थाने सिजादेशे प्राप्ते तं बाधित्वा यदितो वा इति सूत्रेण विकल्पेन अङादेशे अङादेश पक्षे धातोः उपधायाः प्राप्तस्य गुणस्य किङ्पि च इति निषेधे प्राप्ते तं निषेधं बाधित्वा ऋडिदृशोङि गुणः इति सूत्रेण गुणो विधीयते। ऋकारस्य गुणे रपरत्वे अदर्श अति इकारलोपे अदर्शत् एवं च अन्यानि रूपाणि भवन्ति। अदर्शत् अदर्शताम् अदर्शन् अदर्शः अदर्शतम् अदर्शत अदर्शम् अदर्शाव अदर्शाम। अङादेशाभावपक्षे उच्यते ग्रन्थे अङभावे न दृशः दृशश्च्लेः क्सो न दृशः इति सूत्रेण किं क्रियते? दृश धातोः परस्य च्लेः स्थाने प्राप्तस्य कसादेशस्य निषेधो विधीयते। कसादेश विधायकं सूत्रं स्मर्यताम्। शल इगुपधादनिटः कसः। शलन्तात् इगुपधात् अनिटः धातोः परस्य च्लेः स्थाने कसादेशो भवति। अयं दृश धातुः शलन्तः वर्तते, शकारः शल अस्ति, इगुपधः अस्ति, उपधायाम् इक् वर्तते ऋडिकारः, अनिट् अपि वर्तते। अतः दृशधातोः लुङि लकारे च्लेः स्थाने षिजादेशं प्राप्तं बाधित्वा शल इगुपधादनिटः कसः इति सूत्रेण कसादेशः प्राप्तः। तं कसादेशं निषेधति इदं सूत्रं। किं? न दृशः दृशश्च्लेः कुसो न। च्लेः इति तु अनुवृत्तं च्लेः सिच् इति सूत्रात्, कसः इति अनुवृत्तं शल इगुपधादनिटः कसः इति सूत्रात्। अतः सूत्रस्य अर्थो जातः दृशश्च्लेः कुसो न। अनेन सूत्रेण कसादेश निषेधे कृते किं भविष्यति? च्लेः स्थाने सिजादेश एव भविष्यति। सिजादेशे तस्य सिचः प्राप्तस्य इडागमस्य एकाच उपदेशेनुदात्तात् इति निषेधे। अयं सिच् प्रत्ययः अपि झलादिः वर्तते, किञ्च अकित् वर्तते। अतः तस्मिन् झलादौ अकिति सिचि परतः दृश् इति धातोः किं भवति? अमागमो भवति। अमागमे कृते गुण यणि किं रूपं जायते? दृश् इत्यस्य द्रश् इति रूपं जायते। तत्र यः अकारः तस्य हलन्तलक्षणा वृद्धिर्भवति। वृद्धौ कृतायाम् अकारस्य आकारादेशो भवति। तद्राश् इति रूपं जायते। अद्राश् स ति तेः इकारलोपे अप्रिक्त ईडागमे अद्राश् सीत् इत्यत्र द्राश् इति शकारस्य भ्रश्च भ्रश्च इति सूत्रेण मूर्धन्यादेशः। तस्य मूर्धन्यशकारस्य षडोः कहसि इति सिचि परे किं भवति? ककारादेशः। ककारात् परस्य सकारस्य षत्वं। षत्वे कृते क श वर्णयोः योगे क्ष इति रूपं जायते। तेन किं रूपं सिद्ध्यति? अद्राक्षीत्। अद्राक्षीत्
अद्राष्टाम अद्राक्षु अद्राक्षी अद्राष्टम अद्राष्ट अद्राक्षम अद्राक्ष्व अद्राक्ष्म इति सिच्पक्षे रूपम। लृङि लकारे अद्रक्ष्यत अद्रक्ष्यताम अद्रक्ष्यन अद्रक्ष्यः अद्रक्ष्यतम अद्रक्ष्यत अद्रक्ष्यम अद्रक्ष्याव अद्रक्ष्याम एतानि रूपाणि दृश्यधातोः साधयित्वा दर्शितानि। भवतु पाठविरामः। ओम शांति शांति शांति।